ओम श्रीकृष्ण परब्रह्मणे नमः। श्रीकृष्णः कमलानाथो वासुदेवः सनातनः वसुदेवात्मजः पुण्यो लीलामानुषविग्रहः श्रीवत्सकौस्तुभधरो यशोदावत्सलो हरिः चतुर्भुजात्तचक्रासि गदाशङ्खाद्युधायुधः देवकीनन्दनः श्रीशो नन्दगोपप्रियात्मजः यमुना वेगसंहारी बलभद्रप्रियानुजः पूतना जीवितहरः शकटासुरभञ्जनः नन्दव्रजजनानन्दी सच्चिदानन्दविग्रहः नवनीतविलिप्ताङ्गो नवनीतनटो नघः नवनीतनवाहारो मुचुकुन्दप्रसादकः षोडशस्त्रीसहस्रे मधुराकृतिः शुकवागमृताब्धीन्दुर्गोविन्दो योगिनां पतिः वत्सवाटचरोऽनन्तो धेनुकासुरभञ्जनः तृढीकृततृणावर्तो यमलार्जुनभञ्जनः उत्तालतालभेत्ता च तमालश्यामलाकृतिः गोपगोपीश्वरो योगी कोटिसूर्यसमप्रभः इलापतिः परञ्ज्योतिर्यादवेन्द्रो यदोद्वहः वनमालीपीतवासाः पारिजातापहारकः गोवर्धनाचलोद्धर्ता गोपालः सर्वपालकः अजो निरञ्जनः कामजनकः कञ्जलोचनः मधुः मधुरानाथो द्वारकानायको बली बृन्दावनान्तसञ्चारी तुलसीदाबभूषणः श्यमन्तकमणेर्हर्ता नरनारायणात्मकः कुब्जाकृष्णाम्बरधरो मागी परमपूरुषः मुष्टिकासुरचाडूरमल्लयुद्धविशारदः संसारवैरीकंसारिरमुरारीर्नरकान्तकः अनादिब्रह्मचारी च कृष्णाव्यसनकर्षकः शिशुपालशिरच्चेत्ता दुर्योधनकुलान्तकः विदुराक्रूरवरदो विश्वरूपप्रदर्शकः सत्यवाक् सत्यसङ्कल्पः सत्यभामरतो जयी सुभद्रापूर्वजो जिष्णुर्भीष्ममुक्तिप्रदायकः जगद्गुरुर्जगन्नाथो वेणुनादविशारदः वृषभासुरविध्वंसी बाणासुरकरान्तकः युधिष्ठिरप्रतिष्ठाता बर्हिबर्हावतंसकः पार्थसारथिरव्यक्तो गीतामृतमहोदधिः कालीयफणिमाणिक्यरञ्जितश्रीपदाम्बुजः दामोदरो यज्ञभोक्ता दानवेन्द्रविनाशकः नारायणः परं ब्रह्म पन्नगाशनवाहनः जलक्रीडासमासक्तगोपीवस्त्रापहारकः पुण्यश्लोकस्तीर्थपादो वेदवेद्योदयानिधिः सर्वतीर्थात्मकः सर्वग्रहरूपी परात्परः इत्येवं श्रीकृष्णदेवस्य नाम्नामष्टोत्तरं शतम् कृष्णनामामृतं नाम परमानन्दकारकम् अत्युपद्रवदोषघ्नं परमायुष्यवर्धनम् समस्तकामदं सद्यः कोटिजन्मघनाशनम् अन्ते कृष्णस्मरणदं भवतापभयापहम् कृष्णाय यादवेन्द्राय ज्ञानमुद्राय योगिने नाथाय रुक्मिणीशाय नमो वेदान्तवेदिने इमं मन्त्रं महादेवी जपन्नेव दिवानिशं सर्वग्रहानुग्रहभाग सर्वप्रियतमो भवेत् पुत्रपौत्रैः परिवृतः सर्वसिद्धिसमृद्धिमान् निर्विश्यभोगानन्तेऽपि कृष्णसायुज्यमाप्नुयात् इति श्रीनारदपाञ्चरात्रे ज्ञानामृतसारे उमामहेश्वरसंवादे धरणीशेषसंवादे श्रीकृष्णाष्टोत्तरशतनामस्तोत्रम् हरिः ओम्।